ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान्मृत्योर्मक्षेमामृतात् त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान्मृत्योर्मक्षेमामृतात् ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान्मृत्योर्मक्षेमामृतात् उर्वारुकमिवन्दनान्मृत्योर्मक्षेमामृतात् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान्मृत्योर्मक्षेमामृतात् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान्मृत्योर्मक्षेमामृतात् सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान्मृत्योर्मक्षेमामृतात् ॐ महानमोः सम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च नमः श्री सामसदा शिवाय नमो नमः त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान्मृत्योर्मक्षेमामृतात् श्री सामसदा शिवाय नमो नमः।